हरिः ओ गणान्त्वा गणपति हवामहे कविं कवीनामुपवष्टवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नो देवि सेदसादनम् श्री मदत्त यो राजा संराज्य वासो मे नयजते देवसोवा मेहता निहदि गुं शिभवन्ते एतावन्तो एता वै देवानागुं सवाः तदेवास्मे सवान प्रयच्छन्ते तयेनम् पुनस्सुवन्ते भा सुराधा भवति बहु भा वै बह्वश्वायै बह्विकायै बहुव्रीहवायै बहुमाशतिलायै बहुहिरण्यायै बहुहस्तिकायै बहुदासपूरुषायै रैमत्यै पुष्पिमत्यै बहुराय स्पोषाय राजा आस्तो राजा दिराजाय प्रसक्य साहिने नमो भयं वै श्रवणाय कुर्महे समे कामान् काम कामाय मह्यम् कामेश्वरो वै श्रवणो

यो वेदादौ प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः